ओम नमो भगवते वासुदेवाय। भक्तों, हमारे जीवन में श्रीमद् रामायण जी का पाठ बहुत ही महत्व रखता है। रामायण जी का पाठ करने से हमें अनंत पुण्यों की प्राप्ति तो होती ही है, साथ में मन की शांति भी प्राप्त होती है। एक साधारण मनुष्य के जीवन में रामायण का पाठ करना बहुत ही महत्वपूर्ण है। एक श्लोकी रामायण श्रीमद् रामायण जी का संक्षिप्त वर्णन है। एक ही श्लोक में पूर्ण रामायण का फल प्राप्त हो जाता है। एक श्लोकी रामायण 4 पंक्तियों की एक इतनी छोटी सी रामायण है जिसका पाठ करने से आप संपूर्ण रामायण पढ़ने के पुण्यों के बराबर ही फल पाते हैं। तो आइए हम एक श्लोकी रामायण का पाठ करते हैं। जय श्री राम। आदौ राम तपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं
लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम्
एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ
रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं
वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम्
बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम्
पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्।
आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं
हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं
सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं
लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणम् जटायुमरणम् सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम्
एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ
रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनं हत्वा मृगकाञ्चनं
वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलं समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम्
बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम्
पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्। आदौ रामतपवन आदिगमनम् हत्वा मृगकाञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालिनिर्दलन् समुद्रतरणं लङ्कापुरीदाहनम् पश्चात् रावणकुम्भकर्णहननम् एतदि रामायणम्।